श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं पञ्चदशः सर्गः सवीक्षमाणस्तत्र मैथिलीम् अवेक्षमाणश्च अवेक्षमाणश्च महीं सर्वान् तामन् बवैक्षत ैक्षत सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां स नन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बाधां कोकिलाकुलनिस्वनाम्

सर्वर्तु कुसुमैः रम्यैः प्लव प्लवद्भिश्चैः पुष्पितानाम् अशोकानां श्रिया सूर्योद सूर्योदयप्रभां प्रतीप्तामिवस्थो मारुति समुदैक्षत निष्पत्रशाकां विहगैः क्रियमाणामि वासकृ विनिष्पतभिः शतश शतष

सर्वतः सर्वतु सप्तपर्नाश चंपको चंपको चंपकोदास्तता विवि वृद्ध मूला बहुवः शोभन्ते स्म सुपुष्पिताः शतकुंभनिबाके चित्के चित्के ग्रि... चित्ग्रीशिका प्र प्रभा नीलाञ्जननिबाके चित् तत्र शोक सहस्रश नन्दनं विबुदोद्यानम् चित्रं चैत्र रतम यथा अतिष्ठ अतिष्ठ अति अतिवृ

रम्यं मृगगणा विजैः अनेकगन्धप्रभवं पुण्यगन्धं मनोहरम् शैलेन्द्रमिव गन्धाड्यं द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददशा दूरस्थम चैत्य प्रादर्जित मध्य स्तंभ सहस्रेण स्थित कैलास पांडुर प्रवालकृतसोपानं तप्तकाञ्चनवेदिकं प्त काञ्चन द्योतमानमिव द्योतमानमिव श्रिया निर्मलं प्रांशुभावत्वा उल्लिखन्तम्बरं ततो मलिनसंवीतां राक्षसीभिः समावृताम् उपवासकृशां दीनां निश्वसन्ति ओम पुनः पुनः ददश शुक्ल पक्षाद चंद्र चन्द्ररेखामि वामलां मन्दप्रख्यायमानेन प्रभां पिनद् शिखामि पीतनैकेन संवीतां क्लेष्टेन नूतमवाससा सपङ्कामनलङ्कारां विपद्यामि वा पद्मिनीं पीडितां दुःखसन्तप्तां परीक्षीणां तपस्विनीं ङ्गारकेनैव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीन कृशमनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियं जनम जन अपश्यन्तीं पश्यन्तीं राक्षसीगणां स्वगणेन मृगीं मृगिंहीनां स्वगणेनावृतामिव

विशालाक्षीमधिकं मलिनां कृशां तर्कया मासीते ह्रियमाणा तदा तेन रक्षसा कामरूपि यथारूपा हि दृष्टा सा यता तथा रूपेयमङ्गनां पूर्णचन्द्राननां सुभ्रूं चारुवृत्तपयोदरां कुर्व कुर्वतीं प्रभया देवीं सर्वावितिमिरादिशः नीलकण्ठीं बिम्बोष्टीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मफलाशाक्षीं मन्मथस्य रतिं यथा

शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन च विभावमाशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषादि सकलुषामिव अभूतेनापवादेन निपतिवो परोद्यति रक्षोगन निपीडिता अबला मृग शावाक्षी वीक्षाण ततस्तः बांब परिपूर्णेन कृष्णा वक्राक्षिपक्ष्मणा वदनेना प्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्गद्धरां दीनां मंद, पंडिताम् प्रभां नक्षत्रराजस्य कालमेघै इवावृतां तस्य सन्धिः बुद्धिस्तदा सीतां निरीक्ष्य च तथा सीतां निरीक्ष्य च नाम आम्रायणामयोगेन विद्यां प्रशिथिलामिव दुःखेन बुबुधे सीतां हनुमानल अनलङ्कृतां संस्कारेण यथा हीनां वाचमर्तान्तरं गतां तां समीक्ष्य विशालाक्षीं राजपुत्रीम् अनिन्दितां तर्कया मासीतेति कारणैरुपपादयन् वैदेह्या यानि चाङ्गेषु तदा रामोन्वीर्तित कीर्तयत् तान्याभरणजालानि सुकृता कर्णवेष्टौ वेष्टौ चंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचिन्त्र चित्राणि हस्तेष्वाभरणानि च दयाना दयामानी विर चिरयुक्त वातत, वातता संस्थान वंति तान्ये वैतानि मन्ये हम यानि रामोन वकीर्तयत् तत्रयान यान वह वहीनानि तान्य हम नो पलक्षते यान्यस्य नावहीनानि नानि नातानि ना मानि न ना संशयः पीतम कनकपट्टाभम स्रस्तम तद्वसनं शुभम् उत्तरीयं न गासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि धरणि अनयै अनयैवापविद्वानि स्वनवन्ति महान्ति च इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरं तथा म्यनूनं तद्वर्णम तथा श्रीमद यथेतर इं कनक वर्णांगी राम से यस्य मनसो न प्रणश्यति इं सा यत्कृते रामश्चतुर्भिरिह तप्यते कारुण्येन नृशंस्येन मदनेन च स्त्री प्रणष्टेति कारुण्यात् आश्रितेत्यानृत् शंस्यतः पत्नी शोकेन प्रियेति मदनेन च तस्या देव्या यथा रूपम् रामस्य यथा रूपम् रामस्य च यथा रूपम् तस्ये य मसि तेक्षणाम् देव्या मनस्तस्मिस् चास्यं प्रतिष्ठितं तेनेयं सच धर्म आत्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामोहीनो यदनया प्रभु दारयत्यात्मनो देहं नशोकेन अवसीदति दुष्करं कुरते रामो यइमाम् मत्काक्षिणी सीतां विनाम महाबाहु मुहूर्तमपि जीवति एवं सीतान्तता दृष्ट्वा हृष्टः पवनसम्भवः मनसा रामं प्रशशं स च तं प्रभुम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे पञ्चदशः सर्गः